ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथो अष्टादश अध्याय मोक्ष संन्यास योगो। अर्जुन उवाच संन्यासस्य महाबाहो तत्तम् इच्छामि वेदितुं त्यागस्य च ऋषिकेशो पृथक् केशिनिषूदन। काम्यनां कर्मणां नश्यं संन्यासं कवयो विदुः सर्वो कर्मफलो त्यागं प्राहुः विचक्षणा। त्याज्यं दोषवत् इति एके कर्म प्राहु मनीषिणः यज्ञदान तपो कर्म न त्याज्यम् इति च अपरे। निश्चयं शृणु मे तत्र त्यागे भारत सत्यं त्याग हि पुरुष व्याघ्र त्रिविध संप्रकीर्तितः। यज्ञदान तपो कर्म न त्याज्यं कार्यम् एव तत् यज्ञदानं तपश्चैव पावनानि मनीषिणाम्। एतानि अपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतम् उत्तमम्। नियतस्य तु संन्यासः कर्मणो न उपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखम् इति एव यत् कर्म कायक्लेशो हयात् त्यजेत् स कृतराजसं त्यागं नैव त्यागफलं लभेत्। कार्यम् इति एव यत् कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागसात्विकमतः। न देष्टि अकुशलं कर्म कुशले न अनुसज्जते त्यागी सत्त्वसमाविष्ट मेधावी छिन्न संशयः। न हि देहोभृता शक्यं त्यक्तुं कर्माणि अशेषतः। यस्तु कर्मफलो त्यागी सा त्यागी इति अभिधीयते। अनिष्टम् इष्टं मिश्रञ्च त्रिविधं कर्मणः फलं भवति अत्यागिनां पृथक् न तु संन्यासिनां कच्चित्। पञ्चेतानि महाबाहो कर्माणि निबोधो मे सांख्ये कृतन्ते प्रोक्तानि सिद्धये सर्वकर्माणाम्। अधिष्ठानं तथा कर्ता कारणं च पृथक् विधं विविधाश्च पृथक् चेष्टा दैवं चैव अत्र पञ्चमम्। शरीरवाङ्मनो हि यत्कर्म पारोहते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्र एवं सति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृतबुद्धित्वात् न स पश्यति दुर्मतिः। यस्य न अहङ्कृतभावो बुद्धिः यस्य न लिप्यते हत्वा अपि स इमां लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्ता इति त्रिविधो कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधा एव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणु तानि अपि। सर्वभूतेषु येन एकं भावम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु तत् ज्ञानं विद्धि सात्विकम्।
पृथक्त्वेन तु यत् ज्ञानं नानाभावान् पृथक् विधान् वेत्ति सर्वेषु भूतेषु तत् ज्ञानं वृद्धिराजसम्। यत्तु कृष्णवत् एकस्मिन् कार्ये शक्तम् अहेतुकम् अतत्तार्थवत् अल्पञ्च तत्तामसम् उदाहृतम्। नियतं संगरहितम् अरागदेशतः कृतम् अफलप्रेप्सुना कर्म यत् तत् सात्विकम् उच्यते। यत्तु कामेप्सुना कर्म स अहङ्कारेण वा पुनः क्रियते बहुलायासं तत् राजसम् उदाहृतम्। अनुबन्धं क्षयं हिंसाम् अनौवीक्ष्य च पौरुषं मोहात् आरभ्यते कर्म यत् तत्तामसम् उच्यते। मुक्तसंग अनहंवादी धृत्युत्साहसमन्वितः सिद्धासिद्धो निर्विकारः कर्ता सात्विको उच्यते। रागी कर्म फलोपेक्षु लुब्धा हिंसात्मक अशुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तो प्राकृतस्तब्धो शठो नैष्कृतिक अलसः विषादी दीर्घसूत्री च कर्ता तामसो उच्यते। बुद्धिभेदं धृतश्चैव गुणतः त्रिविधं शृणु प्रच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थो सात्विकी। या धर्मम् अधर्मं च कार्यं च अकार्यम् एव च अयथावत् प्रजानाति बुद्धि सा पार्थो राजसी। अधर्मं धर्मम् इति या मन्यते तामसावृता सर्वार्थान् विपरीतान् च बुद्धि सा पार्थो तामसी। धृत्ता या धारयते मनो प्राणेन्द्रियक्रियाः योगेन अव्यभिचारिणा धृतिः सा पार्थो सात्विकी। या तु धर्मकामार्थान् धृत्ता धारयते अर्जुन प्रसंगेन फलाकाङ्क्षी धृतियो सा पार्थो राजसी। या स्वप्नं भयं शोकं विषादं मदम् एव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थो तामसी। सुखं तु इदानीं त्रिविधं शृणु मे भारतसार अभ्यासात् रमते यत्र दुःखान्तं च निगच्छति। यत्तत् अग्रे विषम् इव परिणामे अमृतपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम्। विषयेन्द्रियो संयोगात् यत्तत् अग्रे अमृतोपमं परिणामे विषम् इव तत्सुखं राजसंस्मृतम्। यत् अग्रे अनुबन्धे च सुखं महनम् आत्मनः निद्रालस्य प्रमादर्थं तत्तामसम् उदाहृतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्तं प्रकृतिजयी मुक्तं यत् एभिसात् त्रिभिः गुणैः। ब्राह्मण क्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवै गुणे। शमोदमस्तपो शौचं शान्ति आर्जवम् एव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्मकर्म स्वभावजम्। शौर्यं तेजो धृति द्राक्षं युद्धे च अपि अपलायनं दानम् ईश्वरभावस्य क्षात्रं धर्म स्वभावजम्।
কৃষি গৌরক্ষ বাণিজ্যম বৈশ্যকর্ম স্বভাবজম পরিচর্যা আত্মকং কর্ম শূদ্রস্য অপি স্বভাবজম से से कर्माणि अभिरतः संसिद्धिं लभते नरः स्वकर्मौ निरतः सिद्धिं यथा विन्दति तत् शृणु यतो प्रवृत्ति भूतानां येन सर्वम् इदं ततं सकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयां स्वधर्मो विगुणः परो धर्मात् स्वानुष्ठितात् स्वभावनियतं कर्म कुर्वन् न आप्नोति किल्बिषम् सहजं कर्म कुन्तेयो सदोषम् अपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेन अग्नि इव आवृताः आसक्तबुद्धि सर्वत्र जितात्मा विगतस्प्रियः नैष्कर्म सिद्धिं परमं संन्यासेन अधिगच्छति बुद्धा विशुद्धया युक्तो धृतात्तनं यम् च शब्दादीनो विषयान् त्यक्ता रागदेशो बुधस्य च विभक्तो सेवी लघुवासी यतो वाक्कायमानसः ध्यानयोगपरौ नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नता न शोचित न काङ्क्षितो समो सर्वेषु भूतेषु मद्भक्तिं लभते परम् भक्ता मम अभिजानाति यवन् यचोऽस्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशोते तदन्तरम् सर्वौ कर्माणि अपि सदा कुर्वान् मद्व्यपाश्रयौ मत्प्रसादात् अवाप्नोति शश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमपाश्रितो मच्चित्तः सततं भव मच्चित्तो सर्वो दुर्गाणि मत्प्रसादात् तरीयसि अथो चेत् त्वाङ्गहङ्कारात् न शुष्यसि विनङ्क्ष्यसि यत् अहङ्कारम् आश्रित्य न यत्से इति मन्यसे मिथ्या एष व्यवसायस्ते प्रकृतिस्त्वां न्यक्ष्यति स्वभावजेन कन्तेय निबद्धो सेन कर्मणा कर्तुं न इच्छासि यत् मोहात् करिष्यसि अवश्य अपि तत् ईश्वर सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानम् अख्यातं गुच्छात् गुच्छतरं मया विमृश्य एतत् अशेषेण यथा इच्छसि तथा कुरु सर्वो गुच्छतमं भुवा शृणु मे परमं वचः इष्टोऽसि मे दृढम् इति ततः वक्ष्यामि ते हितं मन्मुना भवो मद्भक्तो मज्जजीवां नमस्कुरु ममेव यस्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न अतपस्काय न अभोक्ताय कदाचन न च अशुश्रूषवे वाच्यं न च मां य अभ्युश्रूयति य इमं परमं गुह्यं मद्भक्तेषु अभिधास्यति
भक्तिं मयि परां कृत्वा ममेव एष्यसि असंशया न च तस्मात् मनुष्येषु कश्चित् मे प्रियकृतं भविता न च मे तस्मात् अन्यो प्रियतरो भुवि अध्यस्यते च य इमं धर्मं संवादम् आवय ज्ञानो यज्ञेनो तेन अहम् इष्टोऽस्मि इति मे मतिः श्रद्धावान् अनुष्यस्य शृणुयात् अपि य नरः स अपि मुक्तो सुखान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चित् एतत् श्रुतं पार्थ त्वया एकेग्रेण चेतसा कच्चित् अज्ञानसम्मोहः प्रणश्यस्ते धनञ्जय नष्टो मोहो श्रुतिलब्धः तत्प्रसादात् मया अच्युत स्थितोऽस्मि गतौ सन्देहः करिष्ये वचनं तव इति अहं वासुदेवस्य पार्थस्य च महात्मना संवादम् इमम् औशोष्यम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतत् गृह्यम् अहं परं युगं जगत्सरात् कृष्णात् साक्षात् कथयत स्वयं राजन संस्मृतो संवादम् इमम् अद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृतो रूपम् अति अद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरो कृष्ण यत्र पार्थ धनुर्धरः तत्र श्री विजया भूति ध्रुवा नीति मति ममः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादश अध्याय हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्।